everyone, today's Sanskrit exam over. So let us do the question paper analysis or answer discussion. First unseen passage, apatita gadhyamsham. संस्कृत भाषा सर्वभाषाणां जननी इत्युच्यते परम अद्यत्वे छात्राणां मध्ये एकः चर्चितः प्रश्नः वर्तते यत् संस्कृतपठने के लाभाः अर्थात् संस्कृतपठनेन जीवनवृत्तेः अवसराः के। वस्तुतः भौतिके युगे ईदृशी जिज्ञासा स्वाभाविकी एव। अस्याः जिज्ञासायाः समुचितं समाधानं सञ्चारमाध्यमेन कर्तुं शक्यते। वयं पश्यामः यत् अद्यत्वे संस्कृतपठनेन नैके लाभाः सन्ति। संस्कृतभाषा विश्वस्य प्राचीनतमासु भाषासु अन्यतमा अस्ति। ऐतिहासिकदृष्ट्या संस्कृते लिखिताः ग्रन्थाः वेदाः महत्त्वपूर्णं स्थानं भजन्ते। आधुनिकसंस्कृतस्य वैज्ञानिकभाषारूपेण सर्वत्र महत्त्वपूर्णं स्थानं दृश्यते। यदा विश्वं कृत्रिममेधाविषये अनुसन्धानं करोति तत्र संस्कृतं महत् साहाय्यं कर्तुं शक्नोति। यतोहि संस्कृतस्य व्याकरणं पूर्णतया वैज्ञानिकम् अस्ति। वर्तमानसमये संस्कृतस्य अध्येतारः शिक्षण, कौशल, चिकित्सा, खगोल विद्या, वास्तुविद्या, IAS प्रभृति सर्वेषु क्षेत्रेषु स्वप्रतिभादर्शनं कुर्वन्ति। अस्माकं संस्कृतिः संस्कृताधारिता अपि। अत एव संस्कृतभाषायाः अध्ययनं जीवनमूल्यपरकं जीवनवृत्तिसाधनपरं च अस्ति। नात्र कोऽपि सन्देहः। एकपदेन उत्तरता सर्वभाषाणां जननी का संस्कृतम्। अस्माकं संस्कृतिः का आधारिता वर्तते। संस्कृतिः आधारिता कस्य व्याकरणं वैज्ञानिकं संस्कृतस्य। पूर्णवाक्येन उत्तरता ऐतिहासिकदृष्ट्या के महत्त्वपूर्णं स्थानं भजन्ते। आन्सर् ऐतिहासिकदृष्ट्या संस्कृते लिखिताः ग्रन्थाः वेदाः महत्त्वपूर्णं स्थानं भजन्ते। सेकेंड क्वेश्चन शिक्षणकौशलादिषु सर्वेषु क्षेत्रेषु के स्वप्रतिभा प्रदर्शनं कुर्वन्ति। अध्येतारः इंस्टेड ऑफ के शिक्षणकौशलादिषु सर्वेषु क्षेत्रेषु अध्येतारः स्वप्रतिभा प्रदर्शनं कुर्वन्ति। थर्ड क्वेश्चन संस्कृतभाषायाः अध्ययनं कीदृशम् अस्ति। संस्कृतभाषायाः अध्ययनं जीवनमूल्यपरकं जीवनवृत्तिसन्धानपरं च अस्ति। थर्ड क्वेश्चन अस्य अनुच्छेदस्य कृते उपयुक्तं शीर्षकं संस्कृतेन लिखता। एनी रेलेवेंट टॉपिक यू कैन राइट। संस्कृत भाषा शिक्षणम और संस्कृत भाषा सर्वजननी संस्कृत भाषा लाइक दैट एनी रेलेवेंट टॉपिक यू कैन राइट। देन यथा निर्देशम् उत्तरता पश्यामः इति क्रियापदस्य कर्तृपदम् ऑप्शन बी वयं। समुचितम् इति विशेषणपदस्य विशेष्यपदम् ऑप्शन ए समाधानम्। हानयः इति पदस्य किं विपर्ययपदं गद्यांशे प्रयुक्तं। लाभाः ऑप्शन सी। अध्येतारः इति कर्तृपदस्य क्रियापदं किं प्रयुक्तं। ऑप्शन डी कुर्वन्ति। खण्डः ख रचनात्मकं कार्यं पत्रलेखनं। भवान् सौरभः स्वमित्रं शाश्वतं प्रति स्वयात्रावृत्तान्तविषये लिखितं पत्रं मञ्जूषायाः पदैः पूरयित्वा पुनः लिखतु। प्रयागराजतः दिनाङ्कः अद्यतः दिनाङ्कः। प्रियमित्र शाश्वत सस्नेहं नमो नमः। अत्र सर्वं कुशलं तत्रास्तु गतसप्ताहे अहं भ्रमणाय शिमलां गतवान्। तत्र पर्वतानां सौन्दर्यं दृष्ट्वा मम मनः अतीव प्रसन्नं जातम्। तत्र शुद्धं पर्यावरणं वर्तते। शिमला हिमाचलप्रदेशस्य राजधानी अस्ति। अतः तत्र सर्वत्र विकासः दृश्यते।
देशात् विदेशेभ्यः च पर्यटकाः भ्रमणाय शिमलाम् आगच्छन्ति। अहमपि शिमलाभ्रमणं कृत्वा आत्मानं धन्यं मन्ये। भवानपि समयं प्राप्य एकवारं शिमलां गच्छेत्। भवदीयं प्रियं मित्रं सौरभः। Question number 3, Chitra Varnanam. So related to the picture, any grammar wise correct 5 sentences if you write, you will be getting mark. And then the next. So fourth question, Anuvadaha. First sentence, मधुर मेरा मित्र है। मधुर और मधुरः मम मित्रम अस्ति। अनेक लोग उद्यान में घूम रहे हैं। अनेके जनाः उद्याने भ्रमन्ति। हम सब घर जा रहे हैं। वयं सर्वे गृहं गच्छामः। राम ने कल संस्कृत गीत गाया। रमा ने कल संस्कृत गीत गाया। ह्यः रमा संस्कृतगीतम् आलापयत् और आलापितवती, आलापनं कृतवती। Any like any word you can use as verb. Then विद्यालय में 100 शिक्षक हैं। विद्यालये 100 शिक्षकाः सन्ति। कल 10 बजे परीक्षा होगी। श्वः 10 परीक्षा भविष्यति अथवा भवेत्। मैं हिंदी भाषा जानता हूँ। अहम हिंदी भाषा जानामि। अधोलिखितवाक्येषु रेखाङ्कितपदेषु सन्धिं सन्धिविच्छेदं वा कुरुत। अभियुक्तः अधिकं च अभियुक्तश्च विसर्गस्य स्थाने हाफ ऑफ द श। बस्यानं विहाय पदातिरेव पदातिः एव। विसर्ग in the place of the letter ra, visarga should be there, then eva. न कहा अपि त्रैलोक्ये मत्सदृशः कोऽपि। Visarga will be changing as O ki matra, then avagraha chinnam P. These all we have done in the sandhi in one shot. Dhing mam evam bhudam. Prathama varnasya panchama varna parivartanam. Here dik. In the place of nga, it should be first. Kavargasya prathama varnam ka. Dik mam evam bhudam. Then sarvatha samyak uktam. Samyak in the place of ga ka. Prathama varnam. Prathama varnasya tritiya varna parivartanam. This samyak plus uktam. अधोलिखितवाक्येषु रेखाङ्कितपदानां समासं विग्रहं वा प्रदत्तविकल्पेभ्यः चित्वा लिखत। किं वनराजपदाय सुपात्रं चीयते? वनराजस्य पदाय। दीने पुत्रे माता कृपया आर्द्रं हृदयं यस्याः सा भवेत् कृपार्द्र हृदया। ऑप्शन ए। कुशलवौ सभां प्रविशतः कुशः च लवः च। ऑप्शन सी। प्रजासुखे सुखं राज्ञः। Prajanam Sukhe is the correct answer, second option. Savyavadhanam na charitralopaya vyavadhanena sahitam. Option B is the correct answer. Question number 7. Adholikitavakyeshu rekhankitapadanam prakriti pratyayau samyojya vibhajya va uchitam uttaram vikalpebhyaha chitva likhata. Vidwan eva chakshushman prakirtitaha. Chakshush plus matup. Option B. मम नृत्यं प्रकृतेः आराधना प्लस टाप आराधना. ऑप्शन सी. चित्ते अवक्रता भवेत्
अवक्र प्लस तल ऑप्शन डी। इदं काचित् व्याघ्रमारी इति व्याघ्रमार प्लस ङीप् ऑप्शन बी। वेदानां महत् प्लस त्व को न जानाति महत्वं फर्स्ट ऑप्शन ए। क्वेश्चन नंबर 8 वाच्यानुसारम् उचितपदैः रिक्तस्थानानि पूरयित्वा संवादं पुनः लिखत। रमे अद्य विलम्बेन कथं। शिवे अद्य अहम् उत्सवं द्रष्टुं गच्छामि ऑप्शन डी। शिव किं तत्र तव सखी अपि गच्छति। नहि तत्र मया एव गम्यते ऑप्शन डी। साधु किं तत्र जनाः अपि उत्सवं पश्यन्ति। आम् तत्र जनैः अपि उत्सवः ऑप्शन ए दृश्यते। देन् 4 रमे अद्य विद्यालये सङ्गीतप्रतियोगिता भवति। शोभनं तत्र मया अपि गीतं गीयते ऑप्शन सी। क्वेश्चन नंबर 9 कालबोधकशब्दैः अधोलिखितदिनचर्यां पूरयत। चरितार्थः प्रातः 7 उद्यानं गच्छति। 8 सः गृहं प्रत्यागच्छति। तस्य प्रथमा कक्षा 9:30 भवति। पादोन 1 सः अध्ययनकार्यात् मुक्तो भवति। सपाद 2 क्रीडितुं क्रीडाक्षेत्रं गच्छति। क्वेश्चन नंबर 10 मंजूषायां प्रदत्तैः उचितैः अव्ययपदैः अधोलिखितवाक्येषु रिक्तस्थानानि पूरयत। गंगा हिमालयात् प्रभवति। यमुना कुतः प्रभवति। विद्यालये श्वः कार्यक्रमः भविष्यति। सहसा वृष्टिः प्रारभत। धनस्य वृथा प्रयोगं मा कुर्युः। क्वेश्चन नंबर 11 अधोलिखितवाक्येषु रेखांकित अशुद्धपदाय उचितपदं चित्वा वाक्यानि पुनः लिखत। क्रीडाक्षेत्रे छात्राः पठन्ति। ह्यः विद्यालयस्य वार्षिकोत्सवः अभवत् ऑप्शन सी। बलिवर्धः शरीरेण दुर्बलः आसीत् ऑप्शन ए। महावृक्षाः सेवितव्यः महावृक्षः सेवितव्यः। क्वेश्चन नंबर 12 अधोलिखितगद्यांशं पठित्वा प्रदत्तप्रश्नानाम् उत्तराणि संस्कृतेन लिखत। आरक्षी सुपुष्टदेहः आसीत्। अभियुक्तश्च अतीव कृशकायः। भारवतः शवस्य स्कन्देन वहनं तत्कृते दुष्करम् आसीत्। स भारवेदनया क्रन्दति स्म। तस्य क्रन्दनं निशम्य मुदितः आरक्षी तमुवाच रे दुष्टा तस्मिन् दिने त्वया अहं चोरिताया मञ्जूषाया ग्रहणात् वारितः। इदानीं निजकृत्यस्य फलं भुङ्क्ष्व अस्मिन् चौर्याभियोगे त्वं वर्षत्रयस्य कारादण्डं लप्स्यसे इति प्रोच्य उच्चैः अहसत्। यथा कथञ्चित् उभौ शवमानीय एकस्मिन् चत्वरे स्थापितवन्तौ। न्यायाधीशेन पुनः स्वघटनायाः विषये वक्तुम् आदिष्टौ आरक्षिणी निजपक्षं प्रस्तुतवती। आश्चर्यम् अघटत्। स शः प्रावारकमपसार्य न्यायाधीशमभिवाद्य निवेदितवान् मान्यवर एतेन आरक्षिणा अध्वनि यदुक्तं तद् वर्णयामि। त्वया अहं चोरितायाः मञ्जूषायाः ग्रहणात् वारितः अतः निजकृत्यस्य फलं भुङ्क्ष्व। एकपदेन उत्तरत। सुपुष्टदेहः कः आसीत् आरक्षी। अभियुक्ताय भारवतः कस्य वहनं दुष्करम् आसीत् शवस्य। कृशकायः कः आसीत् अभियुक्तः। आरक्षी अभियुक्तं प्रति दण्डविषये किं प्रोच्य उच्चैः अवसत्। त्वं वर्षत्रयस्य कारादण्डं भुङ्क्ष्व। दट् सेण्टेन्स् यू केन् रैट्। अभियुक्तः कया क्रन्दति स्म भारवेदनया क्रन्दति स्म। उभौ शवमानीय कुत्र स्थापितवन्तौ चत्वरे स्थापितवन्तौ। निर्देशानुसारम् उत्तरत। त्वं वर्षत्रयस्य कारादण्डं लप्स्यसे। अत्र वाक्ये कर्तृपदं किम्। त्वं। चोरितायाः इति विशेषणपदस्य विशेष्यपदं किं मञ्जूषायाः।
प्रणम्य इति पदस्य किं पर्यायपदं गद्यांशे प्रयुक्तम्? अभिवाद्य। क्वेश्चन नंबर 13। अधोलिखितं पद्यांशं पठित्वा प्रदत्तप्रश्नानां संस्कृतेन उत्तरता। पिता यच्छति पुत्राय बाल्ये विद्याधनं महत्, पितास्य किं तपस्तेपे इत्युक्तिस्तत् कृतज्ञता। पिता कदा विद्याधनं यच्छति? बाल्ये। पिता कस्मै विद्याधनं यच्छति? पुत्राय। कः तपः तेपे अस्य पिता? पूर्णवाक्येन उत्तरता। का उक्तिः कृतज्ञता? अस्य पिता किं तपः तेपे इति उक्तिः कृतज्ञता। पिता पुत्राय कीदृशं विद्याधनं यच्छति? पिता पुत्राय महत् विद्याधनं यच्छति। पिता पुत्राय बाल्ये कीदृशं धनं यच्छति? महत् विद्याधनं यच्छति। निर्देशानुसारम् उत्तरता। सुताय इति पदस्य पर्यायपदं पुत्राय, महत् इति पदस्य विशेष्यपदं विद्याधनं, यच्छति इति पदस्य कर्तृपदं पिता। क्वेश्चन नंबर 15। अधोलिखितरेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत। यः आत्मनः श्रेयः इच्छति, श्रेयः किम्? सुरभिः पुत्रस्य दैन्यं दृष्ट्वा रोदिति, सुरभिः का? त्वं मानुषात् बिभेषि, कस्मात्? काकः कृष्णः भवति, कीदृशः? हरिततरूणां माला रमणीया, केषाम्? क्वेश्चन नंबर 16। मञ्जूषायाः सहायतया अधोलिखितश्लोकस्य अन्वयं पूरयित्वा पुनः लिखत। लतातरुगुल्माः प्रस्तरतले पिष्टाः नो भवन्तु, निसर्गे पाषाणी सभ्यता समाविष्टा न स्यात्। भावार्थः। वने केवलम् एकः एव चातकः स्वाभिमानी पक्षी वसति, सः पिपासितः वा म्रियते अथवा केवलं जलम् इन्द्रदेवं याचते, अर्थात् सः सर्वं न याचते। अधोलिखितानि वाक्यानि घटनाक्रमानुसारं संयोज्य पुनः लिखत। Today also we have done this विचित्रः साक्षी lesson. कश्चन निर्धनः जनः परिश्रमेण किञ्चित् धनम् अर्जितवान्। फर्स्ट सेंटेंस। तेन वित्तेन स्वपुत्रम् एकस्मिन् महाविद्यालये प्रवेशं कारितवान्। सेकेंड सेंटेंस। निर्धनस्य पुत्रः छात्रावासे निवसन् अध्ययने संलग्नः जातः। थर्ड सेंटेंस। पुत्रः छात्रावासे रुग्णः जातः। फोर्थ सेंटेंस। पुत्रस्य रुग्णतां श्रुत्वा पिता व्याकुलः जातः। फिफ्थ सेंटेंस। निर्धनः स्वपुत्रं द्रष्टुं पदातिः एव प्राचलत्। सिक्स्थ सेंटेंस। सायंकालो जातः परं गन्तव्यात् सः पुत्रः दूरे आसीत्। सेवेंथ सेंटेंस। सः पार्श्वस्थिते ग्रामे रात्रिनिवासं कर्तुं कमपि गृहम् उपागतः। एट्थ सेंटेंस। लास्ट क्वेश्चन। अधोलिखितवाक्येषु रेखाङ्कितपदानां प्रसङ्गानुकूलम् उचितार्थं चित्वा लिखत। कश्चन निर्धनः वित्तम् उपार्जितवान्। धनम्। ऑप्शन सी। अपरः वानरः सिंहस्य पुच्छं धुनाति। ऑप्शन बी अन्यः। रसालमुकुलानि भृङ्गाः समाश्रयन्ते। ऑप्शन डी भ्रमराः। वासव अहं पुत्रस्य दैन्यं दृष्ट्वा रोदिमि। ऑप्शन बी इंद्र।